एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षम् स्तवैरर्चेन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः। परमं यो महद्ब्रह्म परमं यः परागणम्। पवित्राणाम् पवित्रं यो मङ्गलानाम् च मङ्गलम्। दैवतम् देवतानाम् च भूतानाम् यो व्ययः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षगे। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणु पापभयापहम्। यानि नामानि गौणानि।